Yeah.
यज्ञेश वैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु ब्रवीत् प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेव नष्टो मास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्या शुचिः भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् न महतावधे तस्य द्रुतोऽभवत् अधरविवदनिरीक्ष्य रामं मुदितमानः परमं प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो श्रुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् मङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो यपाम्पतिः अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यस्त
कविता सूर्याः खगः पूषा खभस्तिमान् सुवर्ण सदृशो भानुः सुवर्ण रेता दिवाकरः हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणि नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष वर्षत्येषा गभस्तिभिः एष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु कविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेजा नष्टसो धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिर् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपाहत
महतावधे तस्य द्रुतो भवत् अधरविपद निवीक्ष्य रामम् उदितमानः परमम् प्रहुषमाणः निशीचरपति संशयम् विदित्वा सुरगणमध्य गतोत्सर्वरेति ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितम् रावणम् जाग्रतो दुष्ट्या युद्धाय समुपस्थितम् दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यम् सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयम् पुण्यम् सर्वसिद्रुविनाशनम् जयावहम् जपे नित्यमक्षयम् परमम् शुभम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुर नमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो यपाम्पतिः बसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्ण रेता दिवाकरः हरिध्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डाम् सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय
मार्तांडाय नमो नमः ब्रह्मे सानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व येषु कविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेव नष्टतो धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिद् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् येन महता वधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष रामम् उदितमानः परमम् प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्य गतोत्सर्वरेति युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेव
तेजस्वी रश्मि भावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः नरो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्राक्षी सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मतु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणि नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः एष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कथवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्तम्
काम च यथागतम् ये तच्छत्वा महादेजा नष्ट शोको भवत्तरा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत्नेन महता वधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्य गतोत्सर्वरेति परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् देवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः
नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्कणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय भग्नये विश्वकर्मणि नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येषाघभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु कविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेव नष्टसो धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्या शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् येन महतावधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति